ओम विष्णु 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 हरि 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 ओम नमः परमात्मने श्री पुराण पुरुषोत्तमस्य विष्णोराज्ञया प्रवर्तमानस्य श्री ब्रह्मणो द्वितीय प्रार्धे श्री श्वेतवाराकल्पे देवस्वतमनन्तरे अष्टाविंशत्तमे कलियुगे कल्पसन्तरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्ते पुण्यक्षेत्रे श्रीकेक्षेत्रे तपोवने आनन्दधामे आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे श्रावणमासे कृष्णपक्षे तृतीयां तथो बुधवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक राशि स्थिते श्री सूर्ये अमुक रास्ते चन्द्र भौम बुध गुरु शुक्र शनिषु एवं ग्रहाग्निविशेषं विशिष्टायां सुपुण्यथौ मम यजमानः स्वस्ति संस्कृति अग्रवालः गोविन्दपुरनिवासिनः जन्मदिवसस्य सु अवसरे आयु आरोग्य ऐश्वर्याभिवृद्ध्यर्थं तथा च सर्वमङ्गलकामना हितवे आदौ गुरुपूजनं तदनन्तरं भगवान् आनन्देश्वर शिवलिङ्गोपरि रुद्राभिषेकर्मणि तदनन्तर गौपूजन सङ्कल्पं च अहं करिष्ये। ॐ जाग्रतो दूरमुदैति देवं तदुषुतश्च तथैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु सङ्कल्पसिद्धिरस्तु। विष्णवे नमः, विष्णवे नमः, विष्णवे नमः। ॐ हरिः ॐ हरिः ॐ हरिः ॐ। ॐ पयः पृथिव्यां पयो खदिगुपयो दिव्यन्तरिक्षे पयोधा पयस्वतीः प्रतिसः सन्तु मह्यं। ॐ भूर्वस्वा श्रीभगवते सां सदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानां तिः पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं दधिस्नानम्। ॐ दधिक्रावणमकारिकं जिष्णु रसस्य वाजिनः सुरभिनो मुखा कृत्प्रण आयुगुङ्खितारिखता। ॐ भूर्वस्वा श्रीभगवते सां सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानां तिः पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं घृतस्नानम्। ॐ भूर्वस्वा श्रीभगवते सां सदाशिवाय नमः। घृतस्नानं समर्पयामि। घृतस्नानां तिः पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं मधुस्नानम्। ॐ मधुवापारिताते मधुक्षरन्ति सिन्धवः माध्विन्नः सन्तु खदिः मधुनक्तमुतो ससु मधुमत पार्थिवगुं रजः मधुद्युरस्तु नः पिता। श्रीभगवते सां सदाशिवाय नमः। मधुस्नानां तिः पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं शर्करास्नानम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं माउर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ भूर्भुवस्वा श्रीभगवते साम्ब सदाशिवाय नमो नमः। शर्करास्नानं समर्पयामि। शर्करास्नानां ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं पञ्चामृतस्नानम्। ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सश्रुतसा सरस्वती तु पञ्चधा सोदेशे भवत्सरिता। ॐ भूर्भुवस्वा श्रीभगवते सां सदाशिवाय नमः। पञ्चामृतस्नानां ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे शमने सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यतां श्रीभगवते साम सदाशिवाय नमो नमः। हरिः ओम हरिः ओम। ओम केशवाय नमः। ओम नारायणाय नमः। माधवाय नमः। गोविन्दाय नमः। प्रक्षालनं। हरिः ओम। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ध्यानं समर्पयामि। पाद्याद्विषं पूज्य सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि। चन्दनं विलेपयामि। त्वां गन्धर्वाकनस्त्वां इन्द्रस्त्वां बृहस्पतिः त्वां मुखदे सोमो राजा ब्रह्मणक्षमालमुच्यतः। भगवान् सद्गुरुदेवाय नमो नमः। चन्दनान्ते अक्षतां समर्पयामि। अक्षतां चन्दनान्ते अक्षतां समर्पयामि। अक्षतान्ते पुष्पाणि समर्पयामि। धूपं आग्रापयामि। प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं नैवेद्यम्। ॐ नाभ्यः सीदन्तरिक्षं श्रेष्ठोद्योः समवर्तता पृथिव्यां भूमिसहस्रोत्रात्था लोकान् कल्पयन्नः। तदनन्तरम् आराधिक्यं कारयितः। ॐ चन्द्रमा मनसो जातसक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत कदलीगरुषं भूतं कर्पूरं प्रदीपितम् आरात्रिकम् अहं कुर्वे तस्य मे वरदो भवः। ॐ भूर्भुवस्व भगवान् सद्गुरुदेवाय नमो नमः। दिव्यारात्रिक्यं समर्पयामि। दिव्यारात्रिक्यान्ते आत्मन्यं जलं समर्पयामि। तदनन्तरं प्रार्थना कारितः। ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो सद्गुरुः प्रचोदयात्। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। नमस्कार। बोलो सद्गुरुदेव भगवान की जय हो। शिवाय नमः नारायणाय माधवाय नमः गोविन्दाय नमः प्रक्षालनाय हरिः ओम ओम गौमयन्तः सन्तु गौमि संतृप्तः गावो सर्वतापासु गवां मध्ये वसाम्यहं भूर्वष्टाकं भूत्यहनुमाताकं ध्याये ध्यानं समर्पयन्ता ध्यानं सम्पूज्य सर्वोपचारार्थे गन्धाक्षरपत्रपुष्पाणि समर्पयन् चन्दनं दिव्यं तां गन्धर्वाकनत्वं त्वां गणपतिः त्वां हरीशो राजाधिकुमारं हरिः ओं गौभ्यो नमः। चन्दनान्ते अक्षरान् समर्पयामि, अक्षरान्ते पुष्पाणि समर्पयामि, पुष्पाणि समर्पयामि। चरणकमलेभ्यो नमो नमः। तदनन्तरं हस्तप्राक्षालनपूर्वकं नैवेद्यं नैवेद्यान्ते आत्मनिन्दं तदनन्तरम् अखण्डफलं समर्पयामि। ॐ जाः फलनीरफला पुष्पाजास्य पुष्पिणीः तिरस्ततिपक्षूतास्तानो चञ्चलं सः। नमः। अखण्डफलान्ते आत्मनिन्दनं समर्पयामि। हस्तप्रक्षालनपूर्वकं नाराचित्यं कारीतः। ॐ चन्द्रमानशूयातसचो सूर्योजायासुखादग्नजायतः कदलीकल्पिशम्भूतं करपूरं प्रदीपितम् आराधिक्यमहं गुरुवे पश्यमि वरदो भावं विदं हविः गतोत्तनं पयोरेतो अस्मासु दत्ता। गुरुष्वः विद्याराधिक्यान्त्यानन्दं तदन्तं प्रार्थनाकारिता मात्रा सर्वभूतानां गावासर्वसुखप्रदाबुद्धिमाकान्तं संकार्यप्रदक्षिणः गवां दृष्ट्वा नमस्कृत्य गुरुवाचे प्रदक्षिणा प्रदक्षिणा कृतायना सप्तद्वीपा सुन्दराः गुरुभ्यो नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। गुरु माता की। सद्गुरुदेव भगवान।